नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः पकित्तै भद्राय नियत्रा प्रणतस्मतम्। रुद्रायै नमो नित्राय गुज्जै धत्तै नमो नमः। जस्मायै सिन्दुरपिन्नै सुखायै सततं नमः। कैलान्यै प्रणत्राविद्धै सिद्धै कुर्मो नमो नमः। नैश्चित्तै भूभितं लक्ष्मै सर्वन्नैते नमो नमः। दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैभ्यः कृष्णाय धूर्मायै सततं नमः। अतिशयमतिरुद्राय नाथास्मै नमो नमः। नमो जगत्प्रतिष्ठायै देवैकृत्यै नमो नमः। या देवी सर्वभूतेषु विष्णुमायेति सर्विता नमस्तुस्ते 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 नमो नमः। या देवी सर्वभूतेषु सेता नित्योऽभिधीयते नमस्तुस्ते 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण स्थिता नमस्तुस्ते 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 नमो नमः। या देवी सर्वभूतेषु निन्दरूपेण संस्थिता नमस्तुस्ते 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 नमो नमः। या देवी सर्वभूतेषु क्षुद्ररूपेण संस्थिता नमस्तुस्ते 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 नमो नमः। या देवी सर्वभूतेषु शस्यारूपेण संस्थिता नमस्तुस्ते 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तुस्ते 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 नमो नमः। या देवी सर्वभूतेषु तिष्ठरूपेण संस्थिता नमस्तुस्ते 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 नमो नमः। या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तुस्ते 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 नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तुस्ते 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 नमो नमः। या देवी सर्वभूतेषु लज्जरूपेण संस्थिता नमस्तुस्ते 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता। नमस्तुस्तै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तुस्तै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तुस्तै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तुस्तै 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 नमो नमः। या देवी सर्वभूतेषु वित्तरूपेण संस्थिता नमस्तुस्तै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तुस्तै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तुस्तै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तुस्तै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तुस्तै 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 नमो नमः। इन्द्रनामधिष्ठाधि भूतनष्टाखिलसूजा भूतेषु सततं तस्मै व्याप्तिदेव्यै नमो नमः। क्षितिरूपेण किं समेतद्रः व्यपशिस्त्रा जगत्तस्मै तस्मै नमो नमः। ॐ सर्वे सुखिनः सन्तु सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। हरि ओम तत्सत्, हरि ओम तत्सत्, हरि ओम तत्सत्।